इमं मे वरुण श्रुधेहवम् अद्याच मृडया त्वामवस्युराचके तत्वायामि ब्रह्मणा वन्दमानः तदाशास्ते यजमानः हविर्भिः अहेडमानः वरुणेह बोध्युरुषगुंसा मान आयुः प्रमोषीः यच्चिद्धिते विशो यथा प्रदेव वरुणव्रतम् मनीमसि द्यविद्यवि यत्किञ्चेदम् वरुणदैव्ये जिनेभिद्रोहम् मनुष्याः चरामसि अचित्ति यत्तव धर्मायुयोपिम मानस्तस्मा देनसो देवरीरिषः कितवासो यद्रिरिपुः न दीवि यद्वाघा सत्यम् उतयन्न विद्म सर्वाता विश्य शिथिरेव देवाथा ते स्याम वरुणप्रिया सह।